तृतीये मासे वा चतुर्थे मासे वा यदा अस्माकं समयः भवति तदा किं प्रयोजनं पिता तु अयं कृष्णः इति नामकरणं करोति तदा प्रयोजनं किमपि न नामकरणानन्तरं सम्मिलिताः रे कृष्ण रे कृष्ण रे कृष्ण इति खलु आह्वयन्ति आह्वानमेव संज्ञायाः प्रयोजनं केवलम् एकादशे अहनि अहं नामकरणं करोमि त्वं कृष्णोऽसि इत्युक्त्वा सायं विरतो भवति किं प्रयोजनम् अतः संज्ञायाः प्रयोजनं सम्बोधनं हस्ताङ्कर्म खलु भवति अतः संज्ञा अन्या संज्ञायाः प्रयोजनम् अन्यत् इति लोके यथा अस्ति तथापि व्याकरणशास्त्रे संज्ञा अन्या संज्ञायाः प्रयोजनम् अन्यत् इति विवेक्तव्यम् अतः सदापि यदा संज्ञा भवति तदा चिन्तनीयं भविष्यति अनेन किञ्चित् प्रयोजनम् यदि संज्ञा इति उच्यते भविष्यति अनेन किञ्चित् प्रयोजनम् इत्येव ज्ञातव्यम् इति स्थितिः पारिभाषिकशब्दः इत्यर्थः अतः इदानीम् अवगतं चतुर्दशसु सूत्रेषु अन्ते विद्यमानानां वर्णानां काचन संज्ञा अस्ति सा च संज्ञा इत् किं फलम् इति अग्रे ज्ञायते सूत्रेणैव सप्रमाणं कथयामः येषाम् अन्त्याः इतः हकारादिषु अकारः उच्चारणार्थः ग्रन्थकारस्य इयं पङ्क्तिः तत्र सूक्ष्मेक्षितया पश्यन्तु अयुन् रूलुक् एवोङ् अयौच् इत्यत्रतु एकैकः एव वर्णः अस्ति हयवर् इत्यत्र द्वौ वर्णौ स्तः हयवर् एवं खलु लिखितं वस्तुतः अस्ति वर्णं भवति ख अ हकारेण सह अकारः अस्ति अतः सर्वेषु व्यञ्जनेषु अपि अकारः अस्ति तत्र पश्यन्तु हयवरट् इति खलु यदि तत्र अकारः न स्यात् मया उच्चारणं कथं करणीयं एवं खलु वक्तव्यं किन्तु अकारेण सहैव तत्र उच्चारणमस्ति तदा ग्रन्थकारस्य सन्देहः उत्पन्नः किं हकारेण सह अकारोपि अस्माभिः गृहीतव्यो वा केवलं हकारो वा इदानीं यण् इति प्रत्याहारः अस्ति यण् प्रत्याहारे यकारः वकारः रेफः नकारश्चेति तैः सह अकारोपि ग्राह्यः उत न इति सन्देहः भवति तदा ग्रन्थकारः आदावेव कथयति हकारादिषु अकारः उच्चारणार्थः अत्र हकारादिषु योऽयम् अकारः श्रूयते सः अकारः केवलम् उच्चारणार्थः नाम उच्चारयितुं वयं न शक्नुमः साक्षात् व्यञ्जनम् इति कृत्वा स्वरेण सह ते तानि व्यञ्जनानि पठितानि अतः इतः परं वयं यण् इति यदि कथयामः तदा यु वु लु लु इत्येव ग्राह्याः तैः सह अकारः न ग्राह्यः केवलम् उच्चारणसौकर्यायैव ते वर्णाः एकैव वर्णः सर्वत्र अकारः अस्माभिः उच्चारितः अतः तत्र भगवान् पतञ्जलिः कथयति न ह्यचमन्तरेण व्यञ्जनस्य उच्चारणं भवति इति पतञ्जलेः वाक्यमिदं न ह्यचमन्तरेण व्यञ्जनस्य उच्चारणं भवति अचमन्तरेण स्वरं विना व्यञ्जनस्य उच्चारणं स्पष्टतया न भवति इत्यर्थः न भवति इति न यु इति उक्तं कथया प्रभवामः खलु स्पष्टतया न भवति इति अतः स्पष्टप्रतिपत्तये दशसु सूत्रेषु ये अकाराः सन्ति ते अकाराः उच्चारिताः अर्थात् ते वर्णाः इतः परं न ग्राह्याः इति द्वादशः अर्थाः वर्णिताः तात्पर्यमपि इमानि माहेश्वराणि सूत्राणि अणानि संज्ञार्थानि येषाम् अन्त्यः
इतः हकारादिषु अकारः उच्चारणार्थः तत्र अतः पुनः रेखा